नमो नमः। पूर्वं वयं समानलम्बे क्षेत्रफलानयनार्थं सूत्रं दृष्टवन्तः। अद्य वयं ज्ञातेवलम्बे इति सूत्रं पश्यामः। तत् सूत्रे किम् उक्तमस्ति? ज्ञातेवलम्बे श्रवणश्रुतौ तु लम्बः फलं स्यान्येतन्तु तत्र। अवलम्बे नाम लम्बे ज्ञाते श्रवणः तथा श्रुतौ तु लम्बः, श्रुतौ लम्बः ज्ञायते। तत् कथं? तर्हि तस्यार्थे साधनार्थम् एकम् उदाहरणं पश्यामः। 50 वदनं यदीयं 5 प्रमितोऽष्टषष्ट्या सव्यो भुजो द्विगुणविंशति संमितोऽन्यः तस्मिन् फलं श्रवणलम्बमिति प्रचक्ष्व। 50 एकसहिता यस्य वदनम्, एकसहिता 50 यस्य वदनं भूः 5 अष्टषष्ट्या सव्यः भुजः नाम लम्बस्य लम्बेन आश्रितः भुजः सव्यभुजः 28 संमितः तथा अन्यः 68 संमितः तथा अन्यः द्विगुणविंशति संमितः। अस्मिन् फलं तथा श्रवणं तथा लम्बं प्रचक्ष्व। अत्र एषः सव्यः भुजः तथा अत्रापि लम्बः तु भवत्येव, परन्तु तदस्माभिः न ग्राह्यमस्ति इत्येतत् निष्कासयामि। तर्हि अत्र अधुना कर्णे ज्ञाते लम्बानयनाय सूत्रं भास्कराचार्यः वदति। तर्हि सा वदति चतुर्भुजान्तस्त्रिभुजे एव लम्बः प्राग्वद्भुजौ कर्णभुजौ महीभुः। चतुर्भुजान्तस्त्रिभुजे एव लम्बः। चतुर्भुजं यद् भवति तस्य अन्तः यत् त्रिभुजं दृश्यते तत्र अवलम्बः साध्यः। अत्र अस्माभिः कर्णः तु न ज्ञायते, परम् अत्र इष्टम् इति कर्णः कल्प्यः, इष्टकर्णः। इष्टम् इत्युक्ते सप्तसप्तति इति कल्पयामि। अधुना अत्र त्रिभुजं कथम् आगतम्? तथा अत्र लम्बः साध्यः। तर्हि साधयित्वा लम्बः प्राप्तः। एवं लम्बः प्राप्तः। तर्हि अत्रापि सः एव लम्बः भवेत्। तर्हि अधुना कर्णे ज्ञाते अस्माभिः लम्बः साधितः। पुनः एकवारं पश्यामः। अत्र सूत्रमस्ति चतुर्भुजान्तस्त्रिभुजे एव लम्बः प्राग्वद्भुजौ कर्णभुजौ महीभुः। चतुर्भुजान्तः त्रिभुजे अवलम्बः साध्यः। यस्य किं किमस्ति नाम भुजः किं तथा भूः किं, भूमिः किं नाम अत्र भुजौ प्राग्वत् भुजौ कर्णभुजौ, कर्ण तथा भुजौ इति भुजौ तथा मही नाम भूः इत्युक्ते एव भूमिः। एवं साधयित्वा यः लम्बः लभ्यते सः एव चतुर्भुजस्य लम्बः स्यात्। तर्हि अग्रिमपर्याये वयं लम्बे ज्ञाते कर्णानयनाय सूत्रं रक्षामः। नमो नमः।